वागर्थाविव सम्पृक्तौ वागर्थप्रतिपत्तये जगतः पितरौ वन्दे पार्वती परमेश्वरौ। पार्वती परमेश्वरौ। नमस्सर्वेभ्यः। एतावता अस्माभिः रघुवंशस्य द्वितीयसर्गे राजा दिलीपः धेनोः नन्दिन्याः सेवां कथं कृतवान् तस्य विषये किञ्चित् अस्माभिः अधीतं। श्लोकाः तत्र आसन्। व्रताय तेनानुचरेण धेनोः निषेधिशेषोऽप्यनुयायी वर्गः न चान्यतस्तस्य शरीररक्षा स्ववीर्यगुप्ता हि मनोप्रसूतिः। व्रताय नाम व्रतम् आचरितुं तेन राज्ञा सर्वेपि अनुयायी वर्गिणः सर्वेपि अनुचराः सेवकाः परिचराः त्यक्ताः। ततः अधुना तस्य सकाशे न कोऽपि वर्तते। सः एकाकी एव गां सेवितुं तत्र वने प्रस्थितः। राजा अस्ति इति कृत्वा तस्य शरीररक्षां कर्तुं कोऽपि भवेत् खलु इति प्रश्नश्चेत् वदन्ति न स्ववीर्यगुप्ता हि मनःप्रसूतिः। मनोवंशे सञ्जाताः नाम रघुवंशीयराज्ञाः राजानः ते तावत् समर्थाः आसन् स्वशरीर रक्षितुम् इति कृत्वा यद्यपि राज्ञा सह न कोऽपि आसीत् तथापि सः स्वयमेव स्वरक्षां पारयितुं स्वरक्षां कर्तुं समर्थः आसीत् इति तत्र अभिप्रायः। ततः अग्रिमे श्लोके महाकवि कालिदासः वदति आस्वादयद्भिः कवलैस्तृणानां। सः राजा दिलीपः गां कथं सेवितवान् तस्य कृते वदन्ति कि सः आस्वादवद् यः कवलः भवति आस्वादवान् कवलः तादृशान् तृणकवलानां सः समूहम् अथवा तादृशम् आस्वादवत् कवलं सः धेनवे अर्पितवान् गवे अर्पितवान् इति अर्थः। इतोपि यत्र यत्र आवश्यकता भवति गोः शारीरिक सेवा यदा करणीया भवति तत्र कण्डूयनम् इत्यादिकं करणीयं भवति। कण्डूयनैः पुनः दंशनिवारणैः वनमक्षिकाः या भवन्ति ताः दशन्ति इति कृत्वा गोरक्षणार्थं तेषां वारणं राज्ञा कृतम्। इतोपि यत्र यत्र सा गच्छति तत्र तत्र अयं राजा अपि तां गामेव अनुसरति। तस्याः पुरतः पृष्ठतः भगवान् दिलीपः गच्छति इति तत्र अभिप्रायः। एवं एतैः प्रकारैः सः गां सेवितवान् इति उक्तं। तथा अग्रिमः एकः श्लोकः आसीत्। तत्र वदति कालिदासः स्थितस्थिताम् उच्चलितप्रयातां निषेदुषीमासनबन्धधीरः जलाभिलाषे जलमाददाना छायेव तां भूमिरन्वगच्छत्। यदा गौः स्थितः भवति स्म। यदा गाम् अथवा गौः स्थिता भवति स्म स्थिताम् अयं स्थितः यदा सा प्रयाति स्म तदा अयं राजा अपि प्रयाति स्म इत्यर्थः। यदा धेनुः उपविशति स्म अयमपि उपविशति स्म। यदा सा धेनुः जलम् अभिलाषिणी भवति स्म अयं तदा राजा दिलीपः अपि जलम् इच्छति स्म। यथा छाया मनुष्यस्य अथवा शरीरस्य अथवा वस्तुनः पृष्ठतः सर्वदा एव भवति छाया इव अयं राजा तस्याः धेनोः मार्गम् अन्वगच्छत् इत्यर्थः षष्ठे श्लोके उक्तः।
ततः अयं राजा यद्यपि सः सर्वं राजवैभवं त्यक्तवान् तथापि स्ववैभवेन एव सः सर्वं राज्यं सर्वं राजलक्ष्मी तेन सकाशे वर्तते, तेन सह वर्तते इति वद्भासते इति तत्र उक्तं। तथा अष्टमः श्लोकः बहु साधु वर्तते। अस्य एकवारं चिन्तनं कृतमासीत्, अद्य पुनः तस्य स्लैड् इत्यादिकं शेर् कृत्वा वयं पश्यामः। अयं श्लोकः अस्ति, लता प्रतानोद्ग्रथितैः सधे केशैः अदिज्य धन्वा विचचारदावं रक्षापदेशान् मुनिः होमधेनोः वन्यान् विनेष्यन्निव दुष्टसत्त्वान्। सः वनं प्रविष्टवान् भगवान् दिलीपः, किन्तु सः शिक्षयन् एव अन्यान् शिक्षयन् एव वने प्रविष्टवान्, वनं प्रविष्टवान् इति तत्र कालिदासः वदति। किन्तु तस्य आकृतिः, तस्य शरीरयष्टि कीदृशी दृश्यते अधुना, तस्य सौन्दर्यं कीदृशं वर्तते तस्य विषये उच्यते। लता प्रतानोद्ग्रथितैः सकेशैः, तस्य केशबन्धः, तस्य केशाः कीदृशाः आसन् उच्यते। लता प्रतानोद्ग्रथितैः, ग्रथितैः टाइड अप by what? Lata pratana, the creepers, by the use of creepers he had tied his hair केशैः। इतोपि कथं कीदृशः सः आसीत्? अधिज्य धन्वा, नाम किं? यः सज्जः वर्तते धनुष्येण सह, धनुना सह। धनुः अपि कीदृशः धनुः? सज्जः नाम तस्य धनुषी या जा भवति सा प्रत्यञ्चा भवति, सा अधुना आरोपिता वर्तते। यदा कदापि तस्य आवश्यकता भवति सः तस्य उपयोगं कर्तुम् अर्हति। तादृशः धनुः तस्य सकाशे, तस्य हस्ते अस्ति। अधिज्य धन्वा, अस्य उपयोगः अग्रे गत्वा भविष्यति इति कृत्वा तादृशं विशेषणं कालिदासेन स्थापितम्। अग्रे गत्वा कहानी में कुछ ट्विस्ट आने वाला है, तो अधिज्य धन्वा वो रेडी है धनुष्य के साथ, ऐसा। विचचार दावम, दावम विचचार, विचचार इति लट लकारः चरितवान, चलितवान, भ्रमितवान इत्यस्मिन् अर्थे अचलत्, अचरत् इत्यस्मिन् अर्थे अयं लिट् लकारः उपयुक्तः। दावम विचचार नाम किं? वने अथवा वनं सः भ्रमितवान्, चलितवान् इत्यर्थः। किमर्थं भ्रमितवान्? रक्षापदेशान् मुनिः होमधेनोः, रक्षा इति एव होमधेनोः रक्षा, मुनिहोमधेनोः रक्षा। मुनेः नाम, मुनि नाम तत्र वसिष्ठः, मुनेः होमः मुनिहोमः, षष्ठी तत्पुरुष। होमधेनोः, होमस्य धेनु या वर्तते सा होमधेनु, मुनिहोमधेनु, तस्याः रक्षा अपदेशात्, तस्याः रक्षां कर्तुं, रक्षा एव व्याजं वर्तते, रक्षा व्याजात् सः वनं प्रविष्टवान्। किमर्थं? दुष्टान् विनिवेश्यन्, दुष्टान्, दुष्टसत्त्वान् नाम दुष्टप्राणिनः ये सन्ति तान् शिक्षयितुं सः वनं प्रविष्टवान् इत्यर्थः। तस्य अन्वय इत्यादिकं दृष्टमासीत्। मल्लिनाथः किं वदति तस्य किञ्चित् पश्यामः। लतानां वल्लीनां प्रतानैः, प्रतानैः कुटिलतन्तुभिः, crickle creepers or there, you know, whatever parts of that crickle, he used that to tie his hair. So swasthita, स्वस्थिता, अत्र किञ्चित् स्थिता टाइपो वर्तते, अहं तत्र परिवर्तनं करोमि। उन्नमय्य इति अर्थः। उन्नमय्यः उपरि कृत्वा, ग्रथिताः ये केशाः तैः लता प्रतानोद्ग्रथितैः केशैः उपलक्षितः कः? राजा दिलीपः इत्यर्थः। सः कीदृशः वर्तते? अधिज्यं नाम आरोपितं। किम् आरोपितम्? उर्विकं धनुः यस्य सः, अधिज्य धन्व इत्यस्य अर्थः। अधिज्यम् आरोपितं
तत्र ऊर्विकम् इति न वक्तव्यं, मौर्विकम् इति वक्तव्यं। मौर्वी इत्यस्य अर्थः भवति धनुः। आरोपित अथवा ऊर्विकम् इत्यपि, और्विकम् इत्यपि शब्दः अस्ति, क्षम्यताम्। और्विकं नाम धेनुः यस्य सः अदिज्य धन्वा सन् इत्यर्थः। मुनिहोमधेनोः रक्षापदेशात्, तत्र सरलम् उच्यते रक्षणव्याजात्। वन्यान् नाम वन्यस्थितान् वन्यभवान् दुष्टसत्त्वान् दुष्टजन्तून् विनेष्यन्, विनेष्यन् नाम किं, शिक्षयन् इव दावं विचचार, दावं वनं प्रविष्टवान् इत्यर्थः। वने चचार इत्यर्थः। अयं सरलमासीत्। अग्रिमः श्लोकः पुनः साधुश्लोकः वर्तते। अधुना सः मुनिहोमधेनोः पालनं करोति, व्रत वैकल्यादिकं सः करोति राजा, तदेव तस्याः पालनम् एव तस्य व्रतं। व्रतम् आचरति इत्यस्मात् तेन सर्वेपि अनुचराः त्यक्ताः। किन्तु किं भवति, यः राजा भवति तस्य प्रासादे अथवा तस्य राज्ये तस्य उभयतः जनाः भवन्ति। जनाः तस्य जय जयकारं कुर्वन्ति, यतो हि सः राजा। अधुना राजदिलीपेन सर्वं त्यक्तमस्ति, किन्तु तस्य जय जयकारं कोऽपि करोति वा, तस्य चिन्तनम् अत्र अस्मिन् श्लोके वर्तितं। तस्य महिमादिकं द्रुमाः अपि गायन्ति, वृक्षाः अपि गायन्ति, जय जयकारं राज्ञः कुर्वन्ति। तच्चित्रणम् अत्र कालिदासेन कृतं वर्तते। विसृष्टपार्श्वानुचरस्य तस्य पार्श्वद्रुमाः पाशभृता समस्य उदीरयामासुरिवोन्मदानाम् आलोकशब्दं वयसां विरावैः। विसृष्टपार्श्वानुचरस्य इदं विशेषणम् अस्ति। कस्य विशेषणं? राज्ञः दिलीपस्य विशेषणम् अस्ति। कीदृशः दिलीपः वर्तते? विसृष्ट, had given up what? Parshvanucharasya. Now he doesn't have his servants along with him. That is the meaning of this pada. Visrushta Parshvanuchara means Raja Dilipah. तस्य षष्ठी विभक्ति कृता वर्तते। विसृष्ट पार्श्वानुचरस्य इतोपि एकं विशेषणं प्रदीयते। पाशभृताः, तत्र एवं कर्तव्यं, टाइपो वर्तते। पाश इति भवेत्, पाशु इति संजातम्। पाशभृता नाम वस्तुतः पाशभृत् इति शब्दः अस्ति। पाशभृत् नाम यः पाशं धरति इत्यर्थः। पाशभृत् अस्य अर्थः भवति वरुणः। तस्य पाशभृता समस्य, वरुणेन समस्य, यः वरुणसदृशः एव वर्तते, भाति, तस्य दिलीपस्य। अधुना दिलीपस्य किम् अस्ति? पार्श्वद्रुमाः, उभयस्थाः, मार्गम् उभयं ये द्रुमाः सन्ति, पार्श्वद्रुमाः, उन्मदानां वयसां विरावैः। There are birds sitting on those vriksha. So it's as though it is appearing that those all kind of birds are singing king's glory, that victory to the king. Here he comes, here the king comes. In, you know, whenever Raja or a king enters into forest or prasad, actually, that time all the people, they sing his glory. सावधान, राजाधिराज महाराज पधार रहे हैं। तो ऐसे ही उन्होंने अभी रॉयल एंट्री उनकी हो रही है फॉरेस्ट में। कौन कर रहा है उनका स्वागत? तो वृक्ष उनके स्वागत कर रहे हैं। और वृक्ष कौन से? दो मार्ग के दोनों साइड में खड़े हैं। एक्चुअली वो तो बोल नहीं सकते, लेकिन यहाँ ऐसा साउंड कैसे आ रहा है? बोल रहे हैं उनके ऊपर जो बैठे हुए पक्षी है, मानो वो आवाज कर रहे हैं। सो दिस इज कॉल्ड एक्चुअली
उत्प्रेक्षा अलंकार, whatever is upameya vastu, it is just kalpita. It is not real. Actually they are not singing, they are just making a noise, that's it. But he is imagining that, oh, they are welcoming Raja. That is how the shloka goes. So parshvadrumaha kidrushaha parshvadrumaha कीदृशं स्वागतं ते कुर्वन्ति उन्मदानां वयसां विरावैः उन्मद ये पक्षिणः सन्ति तेषां पक्षीणां विरावैः विरावैः ध्वनिभिः आलोक शब्दम् आलोक शब्दस्य अर्थः भवति जय जयकारम् आलोक इति शब्दस्य अर्थः अत्र आलोक शब्द इति अत्र जय जयकारे उपयुज्यते आलोक शब्दम् उद्गिरयामासुः इव इति अर्थः सो लेट्स सी श्रृंगार एवं अलंकार मध्ये किं भेदः न शृंगार इति रस वर्तते उत्प्रेक्ष इति अलंकारः वर्तते उपमा इति अलंकारः वर्तते तदेव एकः रसः वर्तते यद् यदा वयं किमपि शृण्मः अथवा पठामः तस्मिन् समये भिन्नः भिन्नः रसः कांटेक्स्ट धृत्वा अस्माकम् अन्तःकरणे उत्पद्यते तत्र शृङ्गार इति यदा वयं सुन्दरं चिन्तनं यथा दुष्यन्तः शकुन्तला वने सन्ति ते उभावपि वने स्तः तदा तेषां मध्ये किं वार्तालापः प्रचलति सुन्दरं वर्णनं यत्र भवति तत्र शृङ्गाररसः मनसि उत्पद्यते तत्र शृङ्गाररसं पठित्वा इतोपि भावाः भिन्नाः भिन्नाः भावाः अस्माकं मनसि उत्पद्यन्ते किन्तु अत्र तु अयं श्लोकः अलंकार लाइक प्रसन्नता दिखाने के लिए हाँ अलङ्काराः उपयुज्यन्ते विविधं भावं प्रकाशयितुम् एव तेषामपि उपयोगः शब्दार्थालङ्कारः शब्द अलङ्कारः अर्थालङ्कारः इति प्रकारद्वयं वर्तते शब्दैः यदि तत्र शब्दचमत्कृति वर्तते चेत् तत्र शब्दालङ्कारः यथा निजरुदि विकसन्तः सन्ति सन्तः कियन्तः अयं शब्दालङ्कारः अत्र किं वर्तते अनुप्रासः वर्तते अनुप्रासः नाम समानानां शब्दानां पुनः पुनः तत्र उपक्षेपः निजरुदि विकसन्तः सन्ति सन्तः कियन्तः सकारस्य पुनः पुनः आवर्तनं वर्तते सः शब्दं मनसि निधाय शब्दालङ्कार अर्थेषु तु भिन्नाः अर्थं दृष्ट्वा अलङ्कारः उपस्थापयितुं शक्यते उत्प्रेक्षालङ्कार इति अर्थालङ्कारः वर्तते उत्प्रेक्ष इत्यस्मिन् स्पेशल किं भवति विशेषं किं भवति तत्र उपमानं यद् भवति खलु वस्तुतः तत्र न उपमेय वस्तु मध्ये तद् न भवति यथा वने जय जयकारं कर्तुं तस्य सेवकाः न सन्ति किन्तु तेषां किं कृता वर्तते संभावना कृता वर्तते व्यक्त कृता वर्तते सः उत्प्रेक्षा भवति उपमा अलङ्कारे किञ्चित् इतोपि भेदः वर्तते उपमा अलङ्कारे तत्र सादृश्यं प्रदर्श्यते उपमेय वस्तु या वर्तते तेन सहितम् उपमेयस्य तत्र सादृश्य उभयत्र अपि साधारणधर्मः तत्र ये केऽपि गुणाः सन्ति तेषां सदृश्यता तत्र दर्श्यते उदाहरणम् अस्माभिः प्रथमे सर्गे तु बहवः उपमा अलङ्काराः दृष्टाः एकम् उदाहरणम् आसीत् राजा दिलीपः सुदक्षिणा च रथमध्ये उपविशन्तः तत्र गच्छन्ति वसिष्ठाश्रमं गच्छन्ति तेषाम् उपमा पश्यन्तु कीदृशं यथा मेघः आगच्छति मेघस्य उपरि ऐरावतः भवति ततः विद्युत् भवति अधुना उभयत्र साम्यं तत्र प्रदर्श्यते इति कृत्वा सः उपमा अलङ्कारः मेघस्य कल्पना रथस्य सादृश्यं मेघेन ऐरावतस्य सादृश्यं राज्ञा तथा विद्युत् या वर्तते तस्याः सादृश्यं सुदक्षिणया तत्र समानता
दर्शिता, मिलाप तेषां दर्शितः खलु, सः उपमालङ्कारः। तथा उत्प्रेक्षामध्ये किञ्चित् भेदः वर्तते। उत्प्रेक्षामध्ये वस्तुतः तत् नास्ति, किन्तु कल्पना क्रियते, ओ एवम् इति। अस्तु, आलोकशब्दं नाम जयः, एतद् न दृष्टं खलु। पार्श्वभृताः नाम वरुणेन समस्य तुल्यस्य, he was, the king was like a Varuna itself. तस्य राज्ञः पार्श्वद्रुमाः, पार्श्वयोः द्रुमाः, उन्मदानाम् उत्कटमदसां वयसां खगानां विरावैः नाम शब्दैः आलोकस्य शब्दम्, आलोकम् आलोकय इति शब्दस्य अर्थः अत्र प्रदत्तं, जय शब्दम् इति अर्थः, आलोको जय शब्दस्य इति विश्वकोशः। उद्गीरयामासुः, अत्रापि पुनः उदीरयामासुः इति वक्तव्यम्, अवदन् इव, as though they spoke जय शब्दम्, they utter, that is the meaning. मरुत्प्रयुक्ताश्च मरुत्सखाभं तमर्चमादा तमर्चमारादभिवर्तमानम् अवाकिरन् बाललताप्रसूनैः आचारलाजैरिव पौरकन्याः। यदा राजा पुनः प्रविशति तत्र किं किं भवति, जय जयकारं कुर्वन्ति जनाः। ततः अनन्तरं पौरकन्याः याः भवन्ति ताः किं कुर्वन्ति, राज्ञः स्वागतार्थं तत्र पुष्पवर्षावं कुर्वन्ति, पुष्पं वर्षन्ति, पुष्पाणि वर्षन्ति इति तत्र सम्प्रदायः वर्तते। किन्तु अधुना सः राजा एकाकी वर्तते, एकाकी गाम् उपसेवति, अधुना तस्य स्वागतम् इत्यादिकं के कुर्वन्ति। तत्र उक्तं यः मरुत् वर्तते खलु, यः वायुः वर्तते खलु, सः तस्य मित्रः। सः मित्रः राजा दिलीपः आगच्छति इति कृत्वा सः तत् मित्रं तत्र आगच्छति, वरुणः तत्र, वायुः तत्र आगच्छति, सः चिन्तयति कि अहम् अस्य स्वागतं करोमि इति। कथं सः स्वागतं करोमि, राज्ञः उच्यते मरुत्प्रयुक्ताश्च मरुत्सखाभं तमर्च, तस्य अधुना एवं पश्यन्तु, मरुत्प्रयुक्ताः, मरुत्प्रयुक्ताः मीन्स् वाट्, मरुत् इत्यस्य अर्थः भवति वायुः। सो agitated by marut, prayukta means what, agitated, the shaken by what, marut. Balalataha, now there are new creepers, balalataha, they are not, aged, balalataha. Abhivartamanam, abhivartamanam, abhitah vartamanam, kim arat marut sakabham archa, one who is the friend of marut is Dilipa. Marut sakabham archa, archanam archanam krutva iti artha. Tam paurakanyah acharalajaihi iva avakiran, again utpreksha. They welcomed, how paurakanya welcome king, in the similar way balalataha acharalajaihi, their with their flowers they just welcome a king, that is the meaning. Avakiran, they रास्ते पे फैलाना पुष्प वगैरह, ऐसा उसका अर्थ है। पुष्प वृष्टि करके राजा का जो पात है उसको ये कर देना। मरुत् प्रयुक्ताः वायुना प्रेरिताः काः बाललताः इत्यादि। आरात् नाम समीपे, अभिवर्तमानम्, आरात् इति शब्दस्य अर्थद्वयं, दूरमपि समीपमपि। अत्र समीपे अर्थे आरात् शब्दः उपयुज्यते, अत्र तत्स्मरन्तु। आरात् दूरसमीपयोः इति अमरकोशः। मरुतः वायोः सखा इति मरुत्सखा नाम किं, वस्तुतः अग्निः इति अत्र उक्तं। सः अग्निः इव भाति तं मरुत्सखाभम् इति अर्च पूज्य, सः राजा अग्नि इव भासते। अधुना अग्नि इति किमर्थम् उच्यते, यः कोऽपि अतिथि वर्तते सः अग्नि, तस्य उपमा अग्निना सह प्रदीयते, अग्निना क्रियते। तं
राजानम् अर्च पूज्यं तं दिलीपं प्रसूनैः नाम किं पुष्पैः। अत्र श्लोके प्रसूनैः आचारलाजैः इति उच्यते। प्रसूनैः नाम पुष्पैः। पौरकन्याः पौराश्च ताः कन्याः इति पौरकन्याः। आचारलाजैः इति भवेत्। आचारत् अत्र किमपि पुनः आचारार्थै लिजै अत्र टाइपो वर्तते। अहं पुनः पश्यामि, अत्र रेड् कृत्वा स्थापयामि। आचारार्थै एवमस्ति वा? आचारार्थैः लाजैः, रैट्? मम सकाशे पुस्तकं नास्ति, एतत् सर्वम् एतावत् कृतम्। अधुना सम्यक् वा? आचारार्थैः लाजैः इति साधु वा? आचारलाजैरेव। तत्तु अग्रिमः शब्दः। अतः अस्य विषये किं चिन्तयति तद्दृश्य। Here there is no sandhi vigraha, so लाजैराचार लाजैरेव। हाँ हाँ, अहं पुनः तस्य साक्षात् दृष्ट्वा एव परिवर्तनं करिष्यामि। हाँ, आचारलाजैः अवाकिरन् तस्य उपरि निक्षिपवत्यः इति अर्थः। सखायम् उपागतः इति उपचरति भावः। नाम किं राजवीथ्यां गच्छन्तं राजानं लाजवर्षणद्वारा पौरकन्याः उपचरन्ति अयं सम्प्रदायः। तथैव अग्निसदृशं तेजस्विनं दिलीपराजम् उपचरितु कामः अग्निसखः वायुः। वनस्थाः बाललताः सम्प्रेर्य हि आस्क्ड देम बाललता creepers to do pushpavarshणम। By through them what he did, वायु welcomed king। सखा आगतः सखायम् उपचरति। यदा मित्रम् आगच्छति तदा मित्रस्य स्वागतं यथा अपरं मित्रं यथा करोति तादृशम् एव अनेन अग्निसखं मत्वा अग्निसखाभं दृष्ट्वा वायुः अग्निसदृशराजानं सेवितवान्, तस्य सेवां कृतवान् इति अर्थः। धनुर्भृतोऽप्यस्य दयाद्रभावम् आख्यातमन्तःकरणैर्विशङ्कः विलोकयन्त्यो वपुरारक्षणां प्रकामविस्तारफलं हरिः। अधुना अयमपि बहु साधु श्लोकः उच्यते। धनुर्भृतः अपि अस्य विशङ्कैः अंतःकरणैः दयाद्रभावम् एतद् इति आख्यातं वपुः हरिण्यः अक्ष्णां प्रकामविस्तारफलम् आपुः। बहु साधु श्लोकः। नाम सज्जनाः साधवः ये भवन्ति तेषाम् आकृतिं दृष्ट्वा एव अन्ये जानन्ति अयं किमपि कोऽपि नाम कापि हानिं न करिष्यति, काम अपि हानिम् अस्माकं न करिष्यति इति निश्चयः भवति। अयं राजा अपि यद्यपि तस्य हस्ते धनुः विद्यते किन्तु धनुष्यं दृष्ट्वा अपि तत्र स्थिताः ये मृगाः सन्ति ते एवं न चिन्तयन्ति कि अयम् अस्मान् हनिष्यति इति। तादृशः विश्वासः राज्ञा सम्पादितः वर्तते। उच्यते धनुर्भृतः नाम किं, येन धनुः धृतः वर्तते, धनुष्पाणि यः वर्तते तस्य षष्ठी विभक्ति कृता। धनुर्भृतः राज्ञः दर्शनं कृत्वा अपि इति अर्थः। धनुर्भृतः अपि अस्य विशङ्कैः अन्तःकरणैः दयाद्रभावम् एतत् उच्यते। विशङ्का नाम विगता शङ्का, तत्र शङ्का एव नास्ति अधुना। शङ्कैः इति वक्तव्यम्। अत्र पुनः अत्र टाइपो वर्तते। नाम भयसंभावना एव न दर्शिता इति अर्थः। निर्भीकैः अन्तःकरणैः
इति उच्यते। भीतिरैः अन्तःकरणैः ते अभुवन् इति अर्थः। पुनः उच्यते दयालो दिलीपस्य देहः निष्कपटस्नेहम् अभिव्यञ्जयति। तस्य कृते पुनः उच्यते धनुर्भृतः अपि अस्य विशङ्कैः अन्तःकरणैः दयाद्रभावम् एतत्, अयं दयाद्रः वर्तते, दयालु वर्तते, तत्र स्नेहं प्रदर्शयितुं शक्यते इति कृत्वा आख्यातं वपुः, तस्य वपुः एव सर्वं वदति इति अर्थः। तेन हरिण्यः, हरिणी, हरिण्यः बहुवचनम्, अक्ष्णां प्रकामविस्तारफलम् आपुः। तस्य कृते मल्लिनाथः किं वदति? वपुः विलोकयन्त्यः हरिण्यः अक्ष्णां प्रकामविस्तारस्य अत्यन्तविशालतायाः फलम् आपुः। What happened? Those lady deer, they started looking at his body, and it is said their eyes, they are, prakama vistar, their size is big, eyes are big. So ऐसा बोलते हैं कि जितने बड़े आईज, उनकी सफलता अभी इनके दर्शन से हो रही है। तो वही यहाँ बोल रहे हरिण्यः अक्ष्णाम फलम आपुः, उनके आंखों ने ये फल प्राप्त किया कि वो राजा दिलीप को देख पा रहे हैं और बहुत समीप से देख पा रहे हैं। तो वही अर्थ, द ऑब्टेन द फ्रूट ऑफ ग्रेट एक्सपेंस ऑफ देयर आईज। सो जितना उनका एक्सपेंस है, आईज का एक्सपेंस है, लाइक हो आश्चर्यम, हाँ आश्चर्यवत् अपि, किन्तु अधुना तेषां नयन साफल्यं जातं, नयनस्य विस्तारं यः वर्तते, विस्तृतता या वर्तते, सा विस्तृता अधुना सफलतां प्राप्तवती इत्यर्थः। बड़े आईज का मतलब बड़े नयनों का क्या प्रयोग? आश्चर्यं सह प्रसन्नता, राइट? आश्चर्य सहित प्रसन्नता वक्तुं शक्यते। किंतु मुख्य भावः अयं यत् उनको इतने बड़े बड़े सुंदर आंखें क्यों दिए? अच्छा देखने के लिए दिए, है ना। तो अभी उन्होंने मानो इनका रूप देख करके वो अभी उनके जो नयन हैं वो अभी तृप्ति को प्राप्त हुए, संतृप्त हो गए, क्योंकि उनका प्रयोजन अभिभूत, इन द सेंस ऑफ अभिभूत। अभिभूत, अभिभूत मतलब लाइक अभिभूत हो गए। अच्छा, अभिभूत शब्द, अभिभूत शब्द का वो अर्थ होता है। हाँ। अच्छा अच्छा, ओके। तो उन्होंने अपना मतलब नयन बंद भी नहीं किया, वो देखते रह गए, ऐसा अर्थ। इतना सुंदर रूप था, इतनी सुंदर राजा की आकृति थी, और वो वपु मतलब हमारा कुछ नहीं, हमें यद्यपि उनके हाथ में धनुष पाणी है, वो उनके हाथ में धनुष है, तो भी उनको ऐसा लगा नहीं कि ये हमें मारेंगे। तो इतनी सुंदर आकृति और इतनी विश्वासजनक राजा की आकृति थी। अत्र उच्यते एतत् निर्भीकैः चेतोभिः विज्ञाय ताः आयतनाम विस्तृत नयनाः मृग्यः निर्निमेष दृष्ट्या विदाउट ब्लैंकिंग देयर आईज, निर्निमेष दृष्ट्या तम विश्रब्धं दृष्टवत्यः निज नयनानाम् अत्यंत वैशाल्यस्य फलं प्राप्तवत्यः। Whatever is the fruit of Vishala Nayana, they obtain that now. That is the so nice. अग्रिमः अस्ति सकीचकैर्मारुतपूर्णरन्ध्रैः कूजद्भिरापादितवंशकृत्यं शुश्रावकुञ्जेषु यशस्वमुच्चैः उद्गीयमानं वनदेवताभिः। शुश्राव, श्रुतवान, सह श्रुतवान, कह श्रुतवान, राजा श्रुतवान। व्हाट इज श्रुतवान? यशः, यशः श्रुतवान। अधुना देयर वाज नो वन इन फॉरेस्ट टू सिंग हिज ग्लोरी, बट
Here Kalidas imagines that all Vanadevata sang his glory. So that is how Kalidas puts Saha Raja Dilipaha Marutapurna Randraihi. Here he says, so Marutaihi Purnakritah Randraha Chedaha. Now whenever there used to be gap, there used to go the air used to go there, and because of that that ear or that randra used to make a sound like what is called pava. Yeah, वेणुवत् तत्र ध्वनिः भवति स्म, तदेव उच्यते मारुतपूर्णरन्ध्रैः कूजद्भिः कीचकैः आपादितवंशकृत्यं कुञ्जेषु वनदेवताभिः उद्गीयमानं यशः शुश्राव. सो अत्र उच्यते शुश्राव, he heard. What he heard? His own glory. But who was singing his glory? Vanadevatabihi. Vanadevataha ye santi. Yaha vanadevataha ताः अस्य यशः गीतवत्यः इत्यर्थः. कुत्र? कुञ्जेषु वनेषु इत्यर्थः. पुनः कीदृशं वर्तते? आपादितवंशकृत्य. आपादितवंशकृत्य नाम वंश इत्यस्य अर्थः भवति बाम्बू ट्री और द वर्क ऑफ बाम्बू ट्री. एक्चुअली क्या बोलते उसको? वंश इत्यस्य सुशीर वाद्यम. मुझे इंग्लिश शब्द क्या होता है उसके लिए? फ्लूट. ओके, हाँ, आई गॉट इट. सो वॉट एवर कार्य इज ऑफ फ्लूट, सेम कार्य वॉज डन बाय दोज वृक्ष एक्सेट्रा. कीचकैः नाम किं? वेणुविशेषैः. आपादित वंशकृत्यम, the karya was performed by those vriksha through vayu. So that is the meaning. Let's see Mallinatha. Sah dilipah marutapurna randraihi. Marutaihi marudvihi randra purnah randrah vrikshah vrikshaihi. अतः कूजद्भिः ध्वनिं कुर्वद्भिः स्वनद्भिः इति अर्थः. कीचकैः वेणुविशेषैः. वेणवः कीचकाः ते स्युः ये स्वनन्ति अनिलोद्धताः. हियर कीचकाः मीन्स वेणुवाद्यं. किन्तु कीदृशः वेणुवाद्यः? ये स्वनन्ति, ये ध्वनिं कुर्वन्ति. अनिलोद्धताः, अनिल इत्यस्य वायु इत्यर्थः भवति. अनिलपूरिताः ये स्वनन्ति, ये ध्वनिं कुर्वन्ति, ते वेणवः अथवा कीचक इति शब्देन उच्यन्ते इति अमरः. वंशः नाम किं? वंश इत्यत्र अत्र अस्य अर्थः वर्तते सुशीरवाद्यम् इति विशेषः. वंशादिकं तु सुशीरम् इति अमरकोशः. आपादितं नाम अत्र आपादितम् इत्यस्य अर्थः कः? सम्पादितं कृतं. किं? वंशस्य कृत्यं, वंशस्य कार्यम. वंश का नाम सुशीरवाद्य का कार्य क्या है? कुछ अच्छा ध्वनि करना. तो वही कार्य किन्होंने किया है? अभी इन्होंने किया है. कीचकैः कृतं, वेणुविशेषैः कृतम् इति अर्थः. आपादितं वंशकृत्यं. कुञ्जेषु नाम लतागृहेषु इति अर्थः. वनदेवताभिः उद्गीयमानम् उच्चैः गीयमानं स्वं यशः सः श्रुतवान् इत्यर्थः. अस्य तात्पर्यम् एवमेव. वने वंशाणां नाम बाम्बुवृक्षाणां रन्ध्रेषु प्रवहतः समीरस्य आपूरणेन. समीरस्य नाम वायोः आपूरणेन ते स्वनन्ति. दे आर naturally they are making a noise, or noise is happening naturally. But तथा वंशी दशापन्नेषु वाद्यं कृत्यं कुर्वत्सु, as though they are like a flute, and as a flute makes a sound,
So there is a sound going on, or swagatam they are doing. Lata griha madhye vanadevataah tar swarena rajnyah kirtihi gayanti, kirtim gayanti iti arthah. एतद् राजा दिलीपः आकर्णयत् श्रुतवान्. अग्रिमः एकः श्लोकः अस्ति. पृक्तस्तुषारैर्गिरिनिर्झराणां मनोकः पुष्पगन्धी तमातपक्लान्त मनातपत्रम् आचारपूतं पवनस्य सेवे. अत्र अधुना कः तस्य सेवां कृतवान् सेवितवान् उच्यते पवनः वायुः दिलीपं सेवितवान्. किन्तु कीदृशं दिलीपम् उच्यते? प्रथमं तत्र उच्यते गिरिनिर्झराणां तुषारैः पृक्तः संपृक्तः सिञ्चितः अनोकः कंपितपुष्पगन्धिपवनः अनातपत्रम् आतपक्लान्तम् आचारपूतं शुषेवे. अधुना एकैकं शब्दं पदं वयं पश्यामः. गिरिनिर्झराणाम् अस्य कः अर्थः? गिरिषु ये विद्यन्ते निर्झराः तेषां निर्झराणां तुषारैः तुषारैः शिखरैः बिन्दुभिः इत्यर्थः. कैः सेवितः राजा? तुषारैः. तुषाराः कुतः आगताः सन्ति चेत् गिरिनिर्झराणां गिरिनिर्झरेभ्यः तुषाराः उत्पद्यन्ते. तेषां गिरिनिर्झराणां तुषारैः पृक्तः संपृक्तः युक्तः संलग्नः इत्यर्थः. अनोकः कंपितपुष्प अनोकहां नाम किं? वृक्षाणाम् आकंपित पुष्पगन्धि यः वर्तते तेषां कंपनेन पुष्पगन्धयुक्तः यः सञ्जातः, वृक्षाणां कंपनेन यः पवनः सुगन्धि जातः पुष्पगन्धवान् यः वर्तते सः पवनः किं कृतवान्? शिशेवे. पवनः सेवितवान्. कं सेवितवान्? उच्यते अनातपत्रम्. अनातपत्रं नाम किम्? आतपत्रम् आतपात् त्रायते इति आतपत्रम्. Now he is in forest. He doesn't have chhatra chamaradi. That kind of king. आतपत्रं त्रम इत्यस्य त्रायते इत्यर्थः. कम त्रायते? आतपात् त्रायते. कस्मात् त्रायते इति चेत् आतपात्. किन्तु अनातपत्रं नाम he doesn't have umbrella. So अनातपत्रं दिलीपं शिशेवे. इतोपि कीदृशः दिलीप वर्तते? आतपक्लान्तं. He is tired because of atapa, a lot of heat, a lot of the sun. Atapa. And acharaputam, one who is pure by his achara. So three visheshanam are used for Dilipa. Anatapatram, he doesn't have his Raja Vaibhava along with him. He has given up because of Vrata Vaikalyadi. He is tired little bit and he is pure by his nature, by his achara. So that is how shloka goes. Girishu nirjaranam, giri nirjaranam, vari pravahanam, tusharaihi sikaraihi iti uchyate. तत्र तुषारौ हिमशिखरौ इति शाश्वतः. पृक्तः नाम संपृक्तः संलग्नः सेवितः इत्यर्थः. अस्य विग्रहं दीयते अनोकहानां वृक्षाणाम् आकम्पित आनिशत् कंपितानि पुष्पाणि तेषां यो गन्धः सः अस्य अस्ति इति. आकम्पित पुष्पगन्धि एषा उपमा अस्ति वृक्षस्य कृते अथवा वायोः कृते एषा उपमा. तादृशः वायु ईषत् कंपित पुष्पगन्धवान्
वायुः इत्यर्थः। एवं शीतः मंदः सुरभिः पवनः वायुः अनाथपत्रं व्रतार्थं परिहृत छत्रं राजानम। अतएव because he doesn't have that umbrella, that's how he's getting tired, because he doesn't have that habit, right?